इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः नरेन्द्रदत्त सेमवालः। आदौ मुख्यवार्ताः। भारतेन कथितं यत् चीनेन सह सम्बन्धानां निरन्तरं सामान्यीकरणेन लाभप्रदपरिणामाः अवाप्स्यन्ते। डॉक्टर जयशंकरः अद्य बीजिंग नगरे चीनदेशस्य उपराष्ट्रपतिना हॉन झेंग इत्यनेन सह मेलनम् अकरोत्। शुभांशु शुक्ला एक्सियोम 4 इति अभियानस्य चालकदलस्य त्रयाणाम् अन्यसदस्यानां च प्रत्यावर्तनयात्रा अद्य सायं समारभत। अमेरिका पेट्रियाट् वायुरक्षासामग्रीं यूक्रेनदेशं प्रति प्रेषयिष्यति, येन युद्धग्रस्त राष्ट्रस्य रशियादेशं विरुध्य प्रवर्तमाने युद्धे साहाय्यं भविष्यति। अपि च भारतीय ऋतुविज्ञान विभागः इत्यनेन आगामी दिवसद्वयं यावत् पश्चिमबंगाल, राजस्थान, गुजरात, मध्यप्रदेश राज्येषु अत्यधिकस्य भीषणवृष्टेः अनुमानं व्यक्तीकृतमस्ति। वार्ताः विस्तरेण। विदेशमन्त्री डॉक्टर एस जयशंकरः जटिल अन्ताराष्ट्रियस्थितौ भारत-चीन-देशयोर्मध्ये मुक्तविचारविनिमयस्य महत्त्वं प्रतिपादितवान्। डॉक्टर जयशंकरः अद्य बीजिंग नगरे चीनदेशस्य उपराष्ट्रपतिना हॉन झेंग इत्यनेन सह मेलनम् अकरोत्। सः अधोरेखितवान् यत् द्वयोः देशयोर्मध्ये सम्बन्धानां निरन्तरं सामान्यीकरणेन परस्परलाभप्रदपरिणामाः जनयितुं शक्यन्ते। अस्यां यात्रावधौ विहिता चर्चा सकारात्मकगतिं प्राप्स्यति इति मन्त्रिणा विश्वासः अपि प्रकटितः। Bilateral relationship has been steadily improving since the meeting of Prime Minister Modi and President Xi Jinping in Kazan last October. I'm confident that my discussions on this visit will maintain that positive trajectory. We have marked the 75th anniversary of the establishment of our diplomatic relations. The resumption of the Kailash Mansarovar Yatra is also widely appreciated in India. Continued normalization of our ties can produce mutually beneficial outcomes. सः अवदत् यत् शंघाई सहयोग संघटने भारतं सफलस्य चीनाध्यक्षस्य समर्थनं करोति। सः श्वः टियाञ्जिन् नगरे शंघाई सहयोग संघटनस्य विदेशमन्त्रिणाम् उपवेशने भागं ग्रहीतुं चीनदेशस्य द्विदिवसीय यात्रायाम् अस्ति। भारतीयान्तरिक्षयात्री समूहस्य नायकः शुभांशु शुक्ला एक्सियोम 4 इति अभियानस्य चालकदलस्य त्रयाणाम् अन्यसदस्यानां प्रत्यावर्तनयात्रा अद्य सायं समारभत। स्पेस एक्स इति संस्थानेन एक्स इत्यस्मिन् लिखिते स्वकीये सन्देशे अस्याः पुष्टिः कृता अस्ति यत् ड्रैगन क्रू कैप्सूल इत्येतस्य अन्ताराष्ट्रिय अन्तरिक्षस्थात्रात् पृथकीकरणं सञ्जातमस्ति। स्पेस एक्स संस्थानम् अस्मिन् सन्देशे अकथयत् यत् अन्तरिक्षयानम् अधुना अन्तरिक्षस्थात्रात् दूरं गन्तुम् एकस्याः ज्वलनशृङ्खलायाः निष्पादनं करिष्यति। अनेन प्रोक्तं यत् ड्रैगन पृथिव्याः वायुमण्डले पुनः प्रवेशं करिष्यति। श्वः कैलिफोर्नियायाः तटे 22 होरासु नीच्चैः आगमिष्यति। सफलागमनस्यानन्तरं चालकदलनायकः शुक्ला अन्ये चालकदलसदस्याः च पृथिव्याः गुरुत्वाकर्षणस्य अनुकूलं भवितुं चिकित्सकानां पर्यवेक्षणे 7 दिवसानां पुनर्वासकार्यक्रमे स्थास्यन्ति। अवधेयं यत् दलनायकः शुक्लावर्यः अन्ताराष्ट्रिय अन्तरिक्षस्थात्रस्य 4 दिवसीय अभियाने अस्ति। सः अन्ताराष्ट्रिय अन्तरिक्षस्थात्रस्य यात्रां कुर्वाणः प्रथमः भारतीयः विंग कमाण्डर राकेश शर्मणः अनन्तरं द्वितीयः भारतीय अन्तरिक्षयात्री सञ्जातः। अमेरिका पेट्रियाट् वायुरक्षासामग्रीं यूक्रेनं प्रति प्रेषयिष्यति, येन युद्धग्रस्त राष्ट्रस्य रशियादेशं विरुध्य प्रवर्तमाने युद्धे साहाय्यं भविष्यति। अमेरिकादेशस्य राष्ट्रपतिः डोनाल्ड ट्रम्पः मेरिल्याण्ड नगरस्य जॉइंट बेस एंड्र्यूस् इत्यत्र प्रसारमाध्यमान् अवदत् यत् सः अद्यापि यूक्रेन देशस्य कृते दीयमानानां पेट्रियाट् प्रक्षेपास्त्राणां संख्यायाः विषये सहमतः नास्ति, परन्तु तेषां कृते कानिचन प्रक्षेपास्त्राणि प्रदास्यन्ते यतः यूक्रेनाय रक्षणस्य आवश्यकता वर्तते। कीव नगरं प्रति कानिचन शस्त्राणां वितरणं स्थगयितुम् अमेरिकायाः निर्णयस्य केवलं सप्ताहद्वयानन्तरं वाशिंग्टन देशस्य एतत् वक्तव्यं समागच्छत्। संस्कृतवार्तायाः संस्करणम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः
आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज़ ऑन AIR इति मोबाइल ऐप इत्यस्मिन् अपि उपलब्धो भविष्यति। भारतस्य विज्ञानस्य दृढनिश्चयस्य च ऐतिहासिकसिद्धिः चन्द्रयान-3 अद्य वर्षद्वयं पूरयति। अस्य अभियानस्य प्राथमिकम् उद्देश्यं चन्द्रस्य दक्षिणध्रुवस्य समीपम् उच्चभूमौ लैण्डर रोवर इत्यनयोः सफलस्थापनम्, आद्यन्तस्थापनस्य परिभ्रमणस्य च क्षमतायाः प्रदर्शनम् आसीत्। अवधेयं यत् वर्षद्वयपूर्वम् अस्मिन्नेव दिने भारतीयान्तरिक्ष अनुसन्धानसङ्घटनम् इत्यनेन विकसितेन LVM-3M4 प्रक्षेपकेण चन्द्रयान-3 सफलतापूर्वकं कक्षायां संस्थापितम् आसीत्। केन्द्रीय नौवहन जलमार्ग मन्त्रिणा सर्वानन्द सोनोवालः इत्यनेन अद्य विशाखापट्टनम नगरे बहुक्षेत्रीय तान्त्रिक्यार्थिक सहयोगाय बे ऑफ बेंगॉल इनिशिएटिव इत्यस्य द्विवार्षिक नौकाश्रय सम्मेलनस्य समारम्भः कृतः अस्ति। अस्मिन् अवसरे श्री सोनोवालवर्यः अवदत् यत् भारतस्य प्रतिवेशी प्रथम इति नीतिः क्षेत्रीय समुद्रीय क्षेत्रे सहयोगस्य नेतृत्वाय तस्य प्रतिबद्धतायाः उदाहरणम् अस्ति। In the 21st century, our ports are no longer just a model interface between land and water, but are an integral part of a dynamic and global supply chain network, inspired by the motto of transformation through transportation and guided by the visionary leadership of our Honorable Prime Minister, Shri Narendra Modi ji. India has made remarkable strides in enhancing the capacity and efficiency of the ports. द्विवार्षिक सम्मेलने क्षेत्रीय समुद्रीय सम्पर्कस्य अविचल प्रतिबद्धतायाः च विषये समुद्रतटीय राष्ट्राणां मध्ये सहयोग संवर्धनाय विचारः भविष्यति। दिल्ल्यां राउज एवेन्यू न्यायालयेन अद्य नेशनल हेराल्ड धनशोधन प्रकरणस्य विषये कांग्रेस दलस्य वरिष्ठनेत्रीं सोनिया गान्धिं समेत्य वरिष्ठनेतारं राहुल गान्धिं विरुध्य प्रवर्तन निदेशालयस्य अभियोजन परिवादस्य संज्ञानम् आदाय स्वस्य आदेशं सुरक्षितम् अकरोत्। न्यायालयेन अस्य मासस्य 29 दिनाङ्के आदेशार्थम् एतत् प्रकरणं सूचीबद्धं कृतमस्ति। नेशनल हेराल्ड प्रकरणस्य पूरक आरोपपत्रस्य संज्ञानं ग्रहीतुं वा इति विषये अयं विषयः सम्बद्धः आसीत्, यस्मिन् कांग्रेस नेतॄणां विरुद्धं धनशोधनस्य आरोपः कृतः अस्ति। सर्वे अभियुक्ताः आरोपपत्रं स्वीकृत्य प्रवर्तन निदेशालयस्य आवेदनस्य विरोधं कृतवन्तः, आरोपान् निराकृतवन्तश्च। एतत् प्रकरणं नेशनल हेराल्ड प्रकरणे पूरक आरोपपत्रस्य संज्ञानग्रहणस्य विषयेन सम्बद्धम् आसीत्, यस्मिन् कांग्रेस नेतॄन् विरुध्य धनशोधनस्य आरोपाः प्रख्यापिताः आसन्। सर्वे एव आरोपिणः आरोपपत्रस्य संज्ञाने प्रवर्तन निदेशालयस्य याचिकां विरुध्य विरोधं प्रकटितवन्तः सन्ति। प्रख्यापिताः आरोपाः निराधाराः सन्ति इति अपि अकथयन्। प्रवर्तन निदेशालयः शस्त्रविक्रेतुः संजय भण्डारी इत्यनेन सम्बद्धस्य धनशोधन प्रकरणस्य विषये कांग्रेस दलस्य वरिष्ठायाः नेत्र्याः प्रियंका गान्धी वाड्रा इत्यस्याः पतिना रॉबर्ट वाड्रा इत्यनेन परिपृच्छा करोति। नवदिल्ल्याः प्रवर्तन निदेशालयस्य कार्यालये एषा परिपृच्छा प्रचलति। इतः पूर्वं वाड्रा तस्य उद्योगसंस्थानद्वारा गुरुग्राम नगरे भूक्रयण सम्बद्धे अन्यस्मिन् धनशोधन प्रकरणे प्रवर्तन निदेशालयेन परिपृष्टः आसीत्। भारतीय ऋतुविज्ञान विभागः इत्यनेन आगामि दिवसद्वयं यावत् पश्चिमबंगाल, राजस्थान, मध्यप्रदेश, झारखण्ड, ओडिशा राज्येषु अत्यधिकस्य भीषणवृष्टेः अनुमानं व्यक्तीकृतमस्ति। आकाशवाण्या सह जातायां विशिष्टवार्तायां ऋतुविज्ञान विभागस्य वैज्ञानिकः डॉक्टर नरेश कुमारः प्रोक्तवान् यत् द्वयोः निम्नदाबप्रणाल्योः सम्भावना अस्ति। एकः उत्तर-पश्चिम-मध्यप्रदेशे तस्य प्रतिवेशि क्षेत्रेषु च, अपरः उत्तर-पश्चिम-बंगालखाड़ी-क्षेत्रे सन्निकटस्थेषु क्षेत्रेषु च भवितुं शक्नोति। राष्ट्रपतिः द्रौपदी मुर्मुवर्या अद्य अपराह्णे भुवनेश्वरं प्राप्तवती। अद्य समारभ्य सा स्वकीयस्य गृहराज्यस्य ओडिशायाः 2 दिवसीयायां यात्रायाम् अस्ति। ओडिशायाः राज्यपालः हरिबाबू कंभाम्पति, मुख्यमन्त्री मोहन राम मांझी च तस्य स्वागतम् अकुर्वन् इति वार्ताः।